श्रीविष्णु अष्टोत्तरशतनाम स्तोत्रम् अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत्। विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धु रादिदेवोदिते स्तुतः। पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारि विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः। हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः। रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः। धर्मेशो धरणीनाथो ध्येयो धर्मभृतां वरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित्सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् राक्षसः कुलनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकीवल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्दो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभुः हयग्रीवो जितरिपु रूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतं सर्वपापहरं पुण्यं दिव्यो रतुलतेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः यस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात्। श्रीकालभैरवाष्टकं देवराजसेव्यमानपावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथकालभैरवं भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवं भजे
शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथकालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वडन्मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथकालभैरवं भजे धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथकालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदंष्ट्रमोक्षणं काशिकापुराधिनाथकालभैरवं भजे अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकन्धरं काशिकापुराधिनाथकालभैरवं भजे भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथकालभैरवं भजे कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम् अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत् विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धु रादिदेवोदिते स्तुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारि विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितोरस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतांवरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित्सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् राक्षसः कुलनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकीवल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्दो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो
वरदेवो जगत्प्रभुः हयग्रीवो जितरिपु रूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतम् सर्वपापहरं पुण्यं दिव्योरतुलतेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः यस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात् देवराजसेव्यमानपावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथकालभैरवं भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथकालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथकालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वडन्मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथकालभैरवं भजे धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथकालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदंष्ट्रमोक्षणं काशिकापुराधिनाथकालभैरवं भजे अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकन्धरं काशिकापुराधिनाथकालभैरवं भजे भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथकालभैरवं भजे कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम् अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत् विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धु रादिदेवोदिते स्तुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारि विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः
हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतांवरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित्सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् राक्षसः कुलनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकीवल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्दो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभुः हयग्रीवो जितरिपु रूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतम् सर्वपापहरं पुण्यं दिव्योरतुलतेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः यस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात् देवराजसेव्यमानपावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथकालभैरवं भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथकालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथकालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वडन्मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथकालभैरवं भजे धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथकालभैरवं भजे
रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदंष्ट्रमोक्षणं काशिकापुराधिनाथकालभैरवं भजे। अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकन्धरं काशिकापुराधिनाथकालभैरवं भजे। भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथकालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम्। अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत्। विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धु रादिदेवोदिते स्तुतः। पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारि विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः। हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः। रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः। धर्मेशो धरणीनाथो ध्येयो धर्मभृतां वरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित्सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् राक्षसः कुलनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकीवल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्दो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभुः हयग्रीवो जितरिपु रूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतं सर्वपापहरं पुण्यं दिव्यो रतुलतेजसः
दुःखदारिद्र्यदौर्भाग्यनाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः यस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात् देवराजसेव्यमानपावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथकालभैरवं भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथकालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथकालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वडन्मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथकालभैरवं भजे धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथकालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदंष्ट्रमोक्षणं काशिकापुराधिनाथकालभैरवं भजे अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकन्धरं काशिकापुराधिनाथकालभैरवं भजे भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथकालभैरवं भजे कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम् अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत् विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धु रादिदेवोदिते स्तुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारि विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतां वरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्
सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् राक्षसः कुलनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकीवल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्दो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभुः हयग्रीवो जितरिपु रूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतम् सर्वपापहरं पुण्यं दिव्यो रतुलतेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः यस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात् देवराजसेव्यमानपावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथकालभैरवं भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथकालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथकालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वडन्मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथकालभैरवं भजे धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथकालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदंष्ट्रमोक्षणं काशिकापुराधिनाथकालभैरवं भजे अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकन्धरं काशिकापुराधिनाथकालभैरवं भजे भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं
काशिकापुराधिनाथ कालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम्। अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत्। विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धु रादिदेवोदिते स्तुतः। पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारि विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः। हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः। रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः। धर्मेशो धरणीनाथो ध्येयो धर्मभृतां वरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित्सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् राक्षसः कुलनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकीवल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्दो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभुः हयग्रीवो जितरिपु रूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतं सर्वपापहरं पुण्यं दिव्यो रतुलतेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः यस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात् देवराजसेव्यमानपावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे भानुकोटिभास्वरं भवाब्धितारकं परं
नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथकालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयम् भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथकालभैरवं भजे। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वडन्मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथकालभैरवं भजे। धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथकालभैरवं भजे। रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदंष्ट्रमोक्षणं काशिकापुराधिनाथकालभैरवं भजे। अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकन्धरं काशिकापुराधिनाथकालभैरवं भजे। भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथकालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम्। अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत्। विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धु रादिदेवोदिते स्तुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारि विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतां वरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित्सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् राक्षसः कुलनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकीवल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्दो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो
यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभुः हयग्रीवो जितरिपु रूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतं सर्वपापहरं पुण्यं दिव्योरतुलतेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः यस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात् देवराजसेव्यमानपावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथकालभैरवं भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथकालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथकालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वडन्मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथकालभैरवं भजे धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथकालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदंष्ट्रमोक्षणं काशिकापुराधिनाथकालभैरवं भजे अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकन्धरं काशिकापुराधिनाथकालभैरवं भजे भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथकालभैरवं भजे कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम् अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत् विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धु रादिदेवोदिते स्तुतः पुण्डरीकः परानन्दः परमात्मा परात्परः
परशुधारि विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतांवरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित्सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् राक्षसः कुलनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकीवल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्दो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभुः हयग्रीवो जितरिपु रूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतम् सर्वपापहरं पुण्यं दिव्योरतुलतेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः यस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात् देवराजसेव्यमानपावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथकालभैरवं भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथकालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथकालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वडन्मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथकालभैरवं भजे धर्मसेतुपालकं त्वधर्ममार्गनाशकं
कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथ कालभैरवं भजे। रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदंष्ट्रमोक्षणं काशिकापुराधिनाथ कालभैरवं भजे। अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकन्धरं काशिकापुराधिनाथ कालभैरवं भजे। भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ कालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम्। इति श्रीमच्छङ्कराचार्यविरचितं कालभैरवाष्टकं सम्पूर्णम्।